आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि झाः। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रतिपादितं यत् क्वाड समूहीकरणं स्वतन्त्रस्य मुक्तस्य समावेशि समृद्धस्य च भारत प्रशान्तस्य कृते प्रतिबद्धम् अस्ति। भारतं 25+2000 वर्षे क्वाड शिखर सम्मेलनस्य आतिथ्यं विधास्यति। अद्य रात्रौ प्रधानमन्त्री मोदी न्यूयॉर्क नगरे भारतीय समुदायस्य समागमं सम्बोधयिष्यति। भारतेन अमेरिका देशस्य डेलावेर नगरे स्वच्छ अर्थव्यवस्था निष्पक्ष अर्थव्यवस्थामालक्ष्य हिन्द प्रशांत आर्थिक रूपरेखा IPEF इत्यत्र सन्धिपत्राणि हस्ताक्षरितानि। श्रीलंका देशे राष्ट्रपति निर्वाचनानां मतगणना द्वितीय चरणे सम्प्राप्ता, यतः प्रथम चरणस्य अपेक्षितं 50% मतानि केनापि प्रत्याशिनेन न प्राप्तानि। अपि च क्रीडा वार्तासु, भारतेन अद्य चेन्नई नगरे प्रथम क्रिकेट निकष स्पर्धायां बांग्लादेश दलं 80+200 धावनांकैः पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना पुष्टि कृता यत् क्वाड समूहः दीर्घकालिक सहभागी भवितुं सज्जः अस्ति, यः परस्पर वृद्धये स्थिरतायै च भारत प्रशांत राष्ट्रैः सह सहकार्यं कर्तुं सज्जः अस्ति। अद्य प्रधानमन्त्रिणः मोदिनः अमेरिका देशस्य त्रिदिवसीय यात्रायाः प्रमुखाणां विषयाणाम् उल्लेखं कुर्वता विदेश सचिवः विक्रम मिश्री वार्ताहरान् ज्ञापितवान्। श्रीमोदी क्वाड नेतृणां शिखर सम्मेलने भागं गृहीत्वा गतरात्रौ डेलावेर नगरे क्वाड सदस्य देशानां नेतृभिः सह द्विपक्षीय उपवेशनं च कृतवान्। अवधेयमस्ति यत् क्वाड इत्यस्मिन् चत्वारः देशाः भारतम् ऑस्ट्रेलिया जापानम् अमेरिका च सम्मिलिताः सन्ति। विदेश सचिवेन एतदपि उक्तं यत् भारतं 25+2000 वर्षे क्वाड शिखर सम्मेलनस्य आतिथ्यं विधास्यति। श्री मिश्री अवादीत् यत् क्वाड नेतृणां शिखर सम्मेलनं द्विपक्षीय उपवेशनैः सह प्रधानमन्त्रिणे मोदिने वैश्विक वृद्धेः शान्तेः सुरक्षायाः च कृते भारतस्य दृष्टिः अभिव्यक्तुं मञ्चः प्रदत्तः। श्री मिश्री अवोचत् यत् प्रधानमन्त्री मोदी अमेरिकीय राष्ट्रपतिं जो बाइडेनस्य कृते आभारं प्रकटितवान् यत् सः क्वाड लीडर शिखर सम्मेलनस्य आतिथ्यं कृतवान् तथा च समूहीकरणे सुदृढीकरणे च तस्य नेतृत्वं कृतवान्। वैश्विक सहकार्यं पोषणार्थं गठबन्धनस्य महत्वं प्रकाशितवान्। पूर्वं शिखर सम्मेलने प्रवदन् प्रधानमन्त्रिणा मोदिना प्रतिपादितं यत् क्वाड समूहीकरणं स्वतन्त्रस्य मुक्तस्य समावेशि समृद्धस्य च भारत प्रशान्तस्य कृते प्रतिबद्धम् अस्ति। प्रधानमन्त्रिणा उक्तं यत् क्वाड देशैः मिलित्वा अनेकेषु क्षेत्रेषु अनेकाः उपक्रमाः विहिताः। क्वाड शिखर सम्मेलनं विहाय प्रधानमन्त्री मोदी गतरात्रौ डेलावेर नगरे बाइडेन महोदयस्य निवासस्थाने अमेरिकी राष्ट्रपतिना सह द्विपक्षीय वार्ताम् अकरोत्। उपवेशनावधौ द्वौ नेतारौ भारत अमेरिका व्यापक वैश्वीकरण नीतिक सन्धिम् अधिकं सुदृढं कर्तुं नूतनानां मार्गाणाम् अभिज्ञानम् अकुरुताम्। सामाजिक अन्तर्जाल पटल माध्यमेन प्रधानमन्त्री मोदी अवादीत् यत् वार्ता अत्यन्तं लाभप्रदा आसीत्। राष्ट्रपतिः बाइडेन सामाजिक माध्यमेषु एकस्मिन् सन्देशे अवादीत् यत् भारतेन सह अमेरिकायाः सन्धिः अद्यत्वे अधिकं सशक्तं निकटतरम् अधिकं गतिशीलं च वरिवर्ति। वार्ताहरैः सह वार्तां पूर्वं विदेश सचिवः विक्रम मिश्री मोदी महोदयस्य बाइडेन महोदयेन सह चर्चायाः विषये अन्य विवराणि अपि ज्ञापितवान्, यत्र 97+200 चोरितानां भारतीय प्राचीन वस्तूनां प्रत्यागमनस्य निर्णयः अपि अस्ति।
प्रधानमंत्री नरेन्द्र मोदी सामाजिक पटल सन्देशे एतासां कलाकृतीनां भारतं प्रति प्रत्यागमनं सुनिश्चेतुं अमेरिकीय प्रशासनस्य राष्ट्रपति जो बाइडेन महोदयाय च धन्यवादम् अयच्छत्। श्री मोदी ऑस्ट्रेलिया प्रधानमंत्री एंथनी एल्बानीस च स्वसमागमनस्य समये परस्परं लाभाय तथा च भारत प्रशांत क्षेत्रस्य शांति स्थिरता समृद्ध्यर्थं व्यापक रणनीतिक संधिम् अधिकं गंभीरं कर्तुं स्वप्रतिबद्धतां पुनः पुष्टिं कृतवन्तौ। हमने मिलकर हेल्थ सिक्योरिटी, क्रिटिकल एंड इमर्जिंग टेक्नोलॉजी, क्लाइमेट चेंज, कैपेसिटी बिल्डिंग जैसे क्षेत्रों में कई सकारात्मक और समावेशी इनिशिएटिव लिए हैं। हमारा मैसेज साफ है, क्वाड इज हियर टू स्टे, टू असिस्ट, टू पार्टनर एंड टू कॉम्प्लीमेंट। अद्य रात्रौ प्रधानमंत्री मोदी न्यूयॉर्क नगरे भारतीय समुदायस्य समागमं संबोधयिष्यति। सः अमेरिका आधारितस्य प्रमुख समवायानां शीर्ष कार्यकारिभिः सह अपि मिलित्वा कृत्रिम बुद्धिमता, क्वांटम कम्प्यूटिंग इत्यादिषु उदयमान प्रौद्योगिकीषु अधिकं सहकार्यम् अन्वेष्टुं निश्चितः अस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतेन अमेरिकादेशस्य डेलावेर नगरे स्वच्छ अर्थव्यवस्था, निष्पक्ष अर्थव्यवस्थामालक्ष्य हिन्द प्रशान्त आर्थिक रूपरेखा आईपीईएफ इत्यत्र सन्धिपत्राणि हस्ताक्षरितानि। विश्व गण्डक दिवसः अद्य आमान्यते। दिवसोऽयं गण्डक संरक्षणस्य महत्वस्य वैश्विक स्मरणत्वेन वर्तते। जलवायु परिवर्तन कारणात्, प्राकृतिक पारिस्थितिकी तन्त्रे विकासस्य कारणात् च गण्डकानां संख्या न्यूना अस्ति। एतेषां भव्य जीवानां भविष्ये अस्तित्वं सुनिश्चेतुं सामूहिक प्रयत्नाः करणीयाः इति दिवसोऽयं प्रकाशयति। श्रीलंका देशे राष्ट्रपति निर्वाचनानां मतगणना द्वितीय चरणे सम्प्राप्ता। यतः प्रथम चरणस्य अपेक्षितं 50% मतानि केनापि प्रत्याशिनेन न प्राप्तानि। निर्वाचनायोगेन उक्तं यत् शीर्षद्वयं अभ्यर्थिनं विहाय अन्ये प्रत्याशिनः किञ्चिदपि मतानि न प्राप्तवन्तः। अन्येषां प्रत्याशिनां द्वितीय तृतीय चरणयोः प्राप्तानि मतानि एतयोः शीर्ष प्रत्याशिनोः मध्ये पुनः वितरितानि भविष्यन्ति। यः प्रत्याशी सर्वाधिकं मतं प्राप्तं करिष्यति सः एव विजेता इति घोषयिष्यते। भारतेन अद्य चेन्नई नगरे प्रथम क्रिकेट निकष स्पर्धायां बांग्लादेश दलं अशीत्युत्तर 200 धावनांकैः पराजितम्। श्रृंखलायां भारतम् 1-0 अंकांतरालेन अग्रत्वं संधत्ते। द्वितीय पाल्यां 15-500 धावनांकानां विशाल लक्ष्यम् अनुसरता बांग्लादेश दलेन 34-200 धावनांकाः एव अधिगताः। रविचन्द्रन अश्विनेन 6 क्रीडकाः स्तोभात् बहिष्कृताः, येन भारतेन व्यापक विजयः अधिगतः। पुनः एकवारं मुख्याः वार्ताः। प्रधानमन्त्रिणा मोदिना प्रतिपादितं यत् क्वाड समूहीकरणं स्वतन्त्रस्य, मुक्तस्य, समावेशी समृद्धस्य च भारत प्रशान्तस्य कृते प्रतिबद्धमस्ति। भारतं 25-2000 वर्षे क्वाड शिखर सम्मेलनस्य आतिथ्यं विधास्यति। अद्य रात्रौ प्रधानमंत्री मोदी न्यूयॉर्क नगरे भारतीय समुदायस्य समागमं संबोधयिष्यति। भारतेन अमेरिका देशस्य डेलावेर नगरे स्वच्छ अर्थव्यवस्था, निष्पक्ष अर्थव्यवस्थामालक्ष्य हिन्द प्रशांत आर्थिक रूपरेखा आईपीईएफ इत्यत्र सन्धिपत्राणि हस्ताक्षरितानि। श्रीलंका देशे राष्ट्रपति निर्वाचनानां मतगणना द्वितीय चरणे सम्प्राप्ता। भारतेन अद्य चेन्नई नगरे प्रथम क्रिकेट निकष स्पर्धायां बांग्लादेश दलं 80-200 धावनांकैः पराजितम् इति वार्ताः।